नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। हरि ओम। ओम आनंद रूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ज्ञानसत्रे संस्कृतशौर्यम् इति पक्षतः आयोजिते विविधेषु स्थलेषु विद्यमानाः सर्वेपि मान्याः विद्वांसः संस्कृतानुरागिणः भारतीयसंस्कृतेः संवर्धनार्थं संपोषणार्थं च बद्धपरिकराः सर्वेपि आत्मीयाः बान्धवाः। संस्कृतशौर्यम् इति वर्गेण आयोज्यमानायाम् अस्यां गोष्ठ्यां समितो वा संस्कृतसम्भाषणं तस्य किं महत्त्वम् इति विषयम् आश्रित्य किञ्चित् उपस्थापयितुम् अयं जनः अवसरं प्राप्तवान्। तदर्थम् आयोजकेभ्यः सर्वेभ्यः विशिष्टतया श्रीमते डॉक्टर राजकुमार महोदयाय कृतज्ञतां विज्ञापयामि। मित्राणि, संस्कृतम् इति शब्दश्रवणमात्रेण सर्वेषामपि भारतीयानां मनसि वेदाः, उपनिषदः, पुराणानि, गीता, रामायणं, शास्त्रम्, आयुर्वेदः, ज्योतिषं, योगः इति सर्वेपि आत्मीयाः विषयाः समुद्भवन्ति। एकोपि एषः एकः भारतीयः नास्ति यस्य जीवने संस्कृतं नास्ति अथवा संस्कृतस्य व्यवहारः नास्ति। संस्कृतं केवलं भाषामात्रमिति न, अपितु अस्माकं जीवनेन सह सम्बद्धा श्वासप्रक्रिया इव एषा संस्कृतिः, एषा माता इव सर्वान् पोषयति, पालयति, संवर्धयति। एकस्मिन् पक्षे एषा एका भाषा निश्चितमेव। भाषा इति कथनेन स्वतः एव भाषणात् भाषा
भाष्यते भाष धातोः अर्थः भाष व्यक्तायां वाचि व्यक्तवाक् भवति भाषा। या कापि भाषा अस्माभिः ज्ञायते, प्रान्तीयभाषाः अस्माकं पार्श्वे सन्ति, व्यवहारे सन्ति, वैदेशिक्यः भाषाः अपि सन्ति। ताः कीदृग्रूपाः, तासां किं रूपं, निश्चितमेव तासां मुखप्रयोगः, व्यक्तरूपेण प्रयोगः दृश्यमानः अस्ति। भवतु नाम आङ्ग्लभाषा, फ्रेञ्च् भाषा, जर्मन् भाषा इति वैदेशिक्यः भाषाः, अथवा अस्माकं भारतवर्षे विविधेषु प्रान्तेषु उच्यमानाः व्यवह्रियमाणाः भाषाः। तद्वत् संस्कृतम् अपि मूलतः भाषा एव। भाषा इति कथनेन एषः अभिप्रायः सुस्पष्टः यत् या भाष्यते, उच्चार्यते, मुखात् निःस्रियते, मुखतः वाक्रूपा जा बहिर्गच्छति, श्रोतुः कर्णाभ्यां या स्वीक्रियते, तेन अर्थः ज्ञायते, तादृशः व्यवहारः अपि क्रियते। एषा प्रक्रिया सर्वासां भाषाणां विषये भवति एव। स्वभावतः संस्कृतविषये अपि एषः स्वभावः, एषा प्रक्रिया सहजा आसीत्। अतः एव एषा भाषा, एतस्यां भाषायाम् एव सर्वेपि विषयाः अस्माकं भारतवर्षे सर्वाणि अपि शास्त्राणि, सर्वाणि अपि तत्त्वानि, विवेचनानि प्रथन्ते स्म। आचार्याः, सः आचार्याः अर्थशास्त्रस्य आचार्याः, कृषिशास्त्रस्य आचार्याः, विधिशास्त्रस्य आचार्याः, स्मृतिग्रन्थानाम् आचार्याः, काव्यानाम् आचार्याः, शास्त्राणां पण्डिताः, सर्वेषामपि एकमेव माध्यमम् आसीत्, संस्कृतम्। किमर्थं नाम एषा व्यवहारपथे आसीत्। चिन्तयन्तु, इदानीं कापि भाषा, प्रान्तीयभाषा, मराठी, गुजराती, तमिल, तेलुगु, ओडिया, बंगला इत्यादि भाषाः व्यवहारपथे अस्ति। अतः तद्विषये तस्यां भाषायां इतरे अपि विषयाः सन्ति, ज्ञानविज्ञानस्य विषयाः सन्ति, कथा, उपन्यास, कवितादयः अपि सन्ति। तद्वत् संस्कृतभाषया सर्वं किमपि अस्ति। अतः एतदेव प्रमाणं नाम संस्कृतं वाग्रूपम् अस्ति, आसीत्। केनचित् कारणेन गत केषुचित् शतकेषु एषा भाषारूपं विहाय केवलं ज्ञानरूपम् आश्रयते। संस्कृतविषये जनाः वदन्ति, संस्कृतविषये जानन्ति, संस्कृतं न व्यवहरन्ति इति एतादृशी स्थितिः आगता। तेन तस्य पृष्ठभागे विशिष्टं कारणं किं? वर्षाणि यावत् विशिष्टतया आङ्ग्लशासनकाले एतस्य संस्कृतस्य विषये एका कतिपय धारणाः प्रसारिताः, ज्ञात्वा एव धारणाभिः मिथ्यावचनं वारं वारम् उच्यते चेत् एकः अस्माभिः एकाम् अजाम् आदाय एकः ब्राह्मणः गच्छन् आसीत्, किन्तु धूर्तैः त्रिभिः वारं वारं तत् उक्तम्, एषः श्वानः, एषः श्वानः, एषः श्वानः, किमर्थं भवान् एतम् आदाय गच्छति इति कथनकारणेन अनन्तरं तस्यापि विश्वासः जातः, ओहो एषः तु श्वानः एव अस्ति इति
तं विहाय सः गच्छति तैः धूर्तैः सा अजा स्वीकृता। अर्थात अनृतं अपि वचनं वारं वारम् उच्यते चेत् विश्वासभूतं भवति तत्। तदेव जातम् अस्माकं जीवने, भारतीय जीवने संस्कृतम् एका धारणा प्रसारिता, संस्कृतं कठिनं, संस्कृतं कठिनं, संस्कृतं कठिनं। बहुषु स्थलेषु, बहुषु प्रसंगेषु, पाठशालासु, विद्याशालासु, प्रत्येकं स्तरे, राजनीतिकस्तरे, सामाजिकस्तरे सः एव प्रचारः जातः, संस्कृतं कठिनं। यद्यपि तत् नास्ति इति सः विचारस्य विषयः। एका धारणा, भ्रान्तधारणा आसीत्। द्वितीया धारणा, संस्कृतं निर्जीवम्, इदानीं न जीवति, तस्याः भाषायाः जीवनं नास्ति। भूतकाले आसीत्, इदानीं तस्याः जीवनं नास्ति, एषा निर्जीवा भाषा, अतः एतस्याः विषये चिन्तनं न करणीयम् इति एतादृशी धारणा अपि प्रसारिता। तृतीया धारणा, भ्रान्तधारणा, संस्कृतं वर्गविशेषस्य भाषा, जातिविशेषस्य भाषा। सर्वेषां भाषा न, सर्वे तद् व्यवहर्तुं न शक्नुवन्ति, तदर्थं सर्वेषां पार्श्वे क्षमता, शक्तिः नास्ति इति तादृशी धारणा अपि प्रसारिता। धारणात्रयम्, एकं संस्कृतं कठिनं, द्वितीयं संस्कृतं निर्जीवं, तृतीयं संस्कृतं वर्गविशेषस्य भाषा इति कथनकारणेन, वारं वारम् एतस्य पुनरुक्तिकारणेन, प्रचारकारणेन आङ्ग्लशासनकाले कदाचित् एषा धारणा अस्माकमपि मनसि दृढीभूता। सोपानक्रमेण बहुषु स्थलेषु बहुषु विषयेषु एतस्य प्रचारस्य कारणेन। तर्हि तस्य स्वतन्त्रतायाः अनन्तरं सा एव धारणा इदानीमपि भ्रान्तधारणा अस्मान् पीडयति। तेन कारणेन अस्माकम् एषः पक्षः विचारणीयः भवति। किं सत्यमेव अस्ति संस्कृतं कठिनं? सर्वासु भाषासु पक्षद्वयं भवति। एका व्यवहाररूपा भाषा भवति, समाजे व्यवहारे आगच्छति, प्रयोगरूपा भवति। तत्र काश्चन अशुद्धयः अपि स्युः कदाचित्, किन्तु प्रयोगे भवति, धारा तत्र प्रवहति। किंच यदा साहित्यं लिख्यते, शास्त्रं लिख्यते, ज्ञानविज्ञानस्य प्रसङ्गः आगच्छति, इतिहासः लिख्यते, भूगोलं लिख्यते, विज्ञानं लिख्यते, तकनीकिविषयः लिख्यते, तस्मिन् विषये तत्तद् विषयक पारिभाषिक शब्दानां प्रयोगः क्रियते, तत्तद् विषयक ज्ञानविज्ञान विषयकः गम्भीरः प्रयोगः क्रियते। अतः पक्षद्वयं भाषायाः भवति एव। सर्वासु भाषासु अस्ति। आङ्ग्लभाषा भवतु नाम, जा आङ्ग्लभाषा उच्यते सा तु सामान्या भवति, किन्तु जा भाषा ग्रन्थस्य भाषा भवति, विदुषां भाषा भवति, विचारस्य, शोधस्य, संशोधनस्य, गवेषणायाः भाषा भवति, सा भाषा भिन्ना भवति। अतः संस्कृतं कठिनम् इति एषा धारणा सम्यक् न। संस्कृतं सरलं। धारणायाः वैपरीत्यं जातं। संस्कृतं सरलं। तस्य कदाचित् चिन्तयतु कश्चित् सामान्यः कार्यकर्ता, यथा इदानीं बहवः जनाः संस्कृतं भाषमाणाः सन्ति, गृहमपि संस्कृतगृहमस्ति, ग्रामः अपि संस्कृतग्रामः अस्ति, बहुषु परस्परं सम्बन्धः अपि संस्कृतेन भवति। तर्हि तेषां प्रयोगविषयं कश्चित् पश्यति चेत् तटस्थरूपेण सः अनुभवति, अहो एतत्तु अतीव सरलम् अस्ति। कोऽपि न वदति संस्कृतं कठिनम् इति, तथा तस्य प्रतिक्रिया न भवति। कारणं किम्? एतत् अभ्यासबलेन, प्रयोगबलेन, पुनरुज्जीवनकारणेन, पुनः व्यवहारकारणेन एषा भाषा अपि अतीव अन्या भाषा इव सरला प्रवाहयुक्ता अस्ति इति जनाः अनुभवन्ति। तस्मिन् समये एव काचित् प्रौढभाषा व्यवह्रियते, सा अपि अस्ति, सा न स्यात् इति न। संस्कृतग्रन्थेषु अत्यन्तं प्रौढिः अपि दृश्यते, प्रौढप्रयोगः दृश्यते, सः प्रयोगः स्यादपि,
नवीनप्रयोगः स्यादपि तत्र सन्देहः नास्ति, किन्तु केवलं सः एव प्रयोगः सः तदेव रूपं संस्कृतभाषायाः अस्ति इति तादृशभ्रान्तधारणा अस्माकं मनसि न स्यात्। संस्कृतम् अतीव सरलं, वारं वारम् उच्यते चेत् संस्कृतं सरलं संस्कृतं सरलं संस्कृतं सरलं तादृशः अनुभवः भवति। यथा कदाचित् गृहे भवामः, माता अस्मान् अनुशास्ति, एवं करोतु, अत्र न गच्छतु, अत्र उपविशतु, शीघ्रं भोजनं करोतु, शीघ्रं शयनं करोतु, वारं वारम् उच्यते चेत् कदाचित् मनसि भावः आयास्यति चेत् एषा माता तु बहु कष्टं जनयति, किन्तु माता भवति, पोषणमपि ददाति, तस्या हृदयं सरलं भवति, तरलं भवति, अस्माकं कृते सर्वथा सा चिन्तयति इति तत्तु सत्यमेव। अतः संस्कृतं तद्वत् सर्वेषां पोषणाय, न केवलम् आत्मनः प्रकाशनाय अपि तु सर्वेषां पोषणाय एषा भाषा प्रवर्तते इति एतादृशी बद्धधारणा अस्माकं भवति चेत् स्वतः एव एतत् सरलं भाषा, एषा सरला भाषा, मनोहरा भाषा, कवीनां भाषा, ललितभाषा, सुमधुरा भाषा, मनोहारिणी भाषा इति एषा बोधः आयाति। अतः भ्रान्तधारणायाः निर्मूलनं करणीयं चेत् पुनः एतस्य प्रयोगः, सरलप्रयोगः क्रियते चेत् सा भ्रान्तधारणा गच्छति। यथा अन्धकारः अस्ति इति कथनकारणेन अन्धकारः दूरीभवति न, अपि तु एकः लघुदीपः आनीयते, उपस्थाप्यते चेत् अन्धकारः स्वतः एव दूरीभवति। अतः अन्धकारस्य दूरीकरणाय केवलम् अन्धकारस्य विषये रोदनेन न भवति, अपि तु प्रकाशमादाय, प्रकाशस्तम्भं दीपम् आदाय उपस्थाप्यते चेत् स्वतः अन्धकारः नश्यति। अतः एषः एकः विषयः संस्कृतं कठिनम् इति भ्रान्तधारणायाः दूरीकरणाय अपि संस्कृतभाषायाः व्यवहारः करणीयः। पुनः संस्कृतं सर्वेषां भाषा। पूर्वमासीत् अस्माकं तृतीया भ्रान्तधारणा। द्वितीया धारणा तु सर्वथा दुष्टा एव, ज्ञात्वा एव निर्जीवा भाषा, निर्जीवा एतस्यां जीवनं नास्ति इति कथनं जीवनं नास्ति चेत् इदानीम् अखिलविश्वस्मिन् संस्कृते एव जीवनम् अस्ति इति जनाः वदन्ति। महोदयाः, महतः प्रमोदस्य एषः विषयः। सम्पूर्णा वसुधा इदानीं संस्कृते एव जीवनम् अस्ति, संस्कृतिः अस्ति, जीवनदर्शनम् अस्ति, जीवनतत्त्वम् अस्ति। तत्रैव सर्वं किमपि ग्लोबलैजेशन् यत् क्रियते, ग्लोबलैजेशन् केवलम् आर्थिकदृष्ट्या न, ग्लोबलैज्ड् व्यू, सर्वविश्वकल्याणचिन्तनं संस्कृतेन भवति, सर्वमानवहितचिन्तनं कल्याणचिन्तनं तत्रैव अस्ति इति इदानीं सम्पूर्णवसुधा चिन्तयति। इदानीं सङ्गच्छध्वं संवदध्वम् इति आदाय एव शपथपाठः क्रियते। इदानीं सूरिनाम राष्ट्रस्य राष्ट्रपतिः अपि वेदम् आदाय एव स्वशपथपाठं कृतवान्, वेदमन्त्रम् उच्चार्य एव शपथपाठं कृतवान्। कारणं तत्रैव तत्त्वम् अस्ति इति ते अनुभवन्ति। अस्माकं कथनकारणेन न, तस्य अनुभवः, जनानां वैदेशिकानामपि अनुभवः, अत्र यत् तत्त्वम् अस्ति सर्वम् अखिलविश्वस्य कृते अस्ति। तत्र कस्यचित् विशेषवर्गस्य कृते वा जातिविशेषस्य, जाति धर्म प्रान्त वर्ण इत्यादि भेदविवक्षा अत्र नास्ति इति जनाः अनुभवन्ति। किञ्च एषा जीवितभाषा, न केवलम् आत्मनः जीवनार्थं चिन्तयति, आत्मनः जीविततां प्रमाणयति, अपि तु अन्यासां भाषाणाम्, अन्यासां संस्कृतीनां, सर्वेषामपि प्राणिनां जीवनार्थम् एतस्यां भाषायां तात्विकं विवेचनं विद्यमानम् अस्ति, सार्वकालिकं सार्वजनीनं च सर्वेषां कृते। तत्र कोऽपि सर्वे भवन्तु सुखिनः उच्यते चेत् सर्वशब्दे कोऽपि किमपि आरक्षणं नास्ति, सर्वशब्दः सर्वं गृह्णाति। जाति प्रान्त धर्म भौगोलिक सीमा इत्यादि निर्विशेषेण सर्वो जनः सुखी भवतु इति चिन्तनं सर्वं स्वीकरोति। तत्र वर्गविशेषस्य कल्याणं भवतु, मम एव कल्याणं भवतु, मम एव सुखं भवतु, अहमेव निरामयः भविष्यामि, तादृशी धारणा अत्र नास्ति इति एतादृशः बोधः सम्पूर्ण जगति
इदानीं प्रसारितः अस्ति संस्कृतकारणेन। यदि केवलं संस्कृते एतत् तथ्यम् अस्ति तर्हि संस्कृतसम्भाषणं किमर्थं करणीयम् इति उच्यते। कदाचित् जनाः वदन्ति संस्कृते तु सर्वम् अस्ति, इदानीम् अनुवादमुखेन सर्वे पठन्ति, गीता रामायणं शास्त्राणि अर्थशास्त्रं वा योगशास्त्रं वा तेषाम् अनुवादग्रन्थाः सन्ति, किन्तु संस्कृतेन एव तस्य व्यवहारः किमर्थं करणीयः, किञ्च संस्कृतेन एव शास्त्राणां पठनं पाठनं अवबोधनं किमर्थं करणीयम् इति एकः प्रश्नः इदानीं भ्रान्तधारणा निरसनानन्तरम् आदौ तु भ्रान्तधारणात्रयं निरसनीयं, तदर्थं यत्नः करणीयः। तदर्थं यत्नः कीदृशः नाम संस्कृतसम्भाषणं। संस्कृतसम्भाषणेन प्रथमा उपलब्धिः नाम संस्कृतभाषा सर्वेषां सर्वत्र इति बोधः आगच्छेत्। तदर्थं संस्कृतस्य प्रयोगः करणीयः। यथा जावती भ्रान्तधारणा प्रसारिता यत् संस्कृतं वर्गविशेषस्य भाषा, तादृश्याः भ्रान्तधारणायाः निरसनार्थं संस्कृतस्य प्रयोगः करणीयः। तेन सा स्वतः एव दूरीभविष्यति। किञ्च द्वितीयम्, इदानीं प्रश्नः यदि क्रियते, भवतु नाम संस्कृते सर्वम् अस्ति, उत्तमता अस्ति, सर्वं जीवनतत्त्वम् अस्ति, संस्कृतेरपि अस्ति, अस्माकं संस्कृतेः भारतीयसंस्कृतेः मूलम् एव संस्कृतम्, एतत् सर्वम् अवगम्यते, तर्हि संस्कृतभाषायाः प्रयोगः किमर्थम्? अनुवादमुखेन ज्ञायते चेत् का हानिः इति एषः एकः प्रश्नः भवति चेत्, कदाचित् भवति अपि, तर्हि तत्र एतत् कथयितुं विवेचयितुं शक्यते। भवन्तः विवेचयन्तु, चिन्तयन्तु, भाषां विहाय यदा रसगोलकस्य स्वादु स्वीकरणीयम्, इदानीं रसगोलकं नास्ति, स्वादु स्वीकरोतु, तद्भवति वा? रसगोलकं विना स्वादु स्वीकरणम्। अमुकपुष्पस्य गन्धः स्वीकरणीयः, सुगन्धः, पुष्पं नास्ति, सुगन्धः स्वीकरणीयः, भवति वा? पिपासा अस्ति, जलं नास्ति, जलस्य तत्त्वविषये विवेचनं भवति। जले अमुकतत्त्वम् अस्ति, जले तत् जलं जीवनमस्ति, जले जलपानेन जीवनं धार्यते इति सर्वविधः तर्कः क्रियते चेत् पिपासा दूरी भवति वा? जलं विना पिपासा दूरीकरणं कथं स्यात्? तद्वत् संस्कृतभाषां विना संस्कृतभाषागत तत्त्वविवेचनं प्रसरति चेत् तत् अनर्थकं भवति। एतादृश अनर्थकवृत्तिः बहुकाले बहुवर्षेभ्यः प्रसारिता अस्ति। पूर्वमेतत् नासीत्। यदा एतेषां तत्त्वानाम् उल्लेखः संस्कृतभाषया जातः, तस्मिन् समये एतादृशी स्थितिः नासीत्। मध्ये कालं सा कथमपि अपसारिता, व्यवहारपथतः अपसारिता चेत् एतादृशः तर्कः प्रसरति यत् अनुवादमुखेन भिन्न माध्यमेन तस्य बोधः भवति, तर्हि भाषायाः बोधः किमर्थम्? इदानीं चिन्तयतु, शेक्स्पियर् पठनं चेत्, शेक्स्पियर् साहित्यं पठनीयं चेत्, ज्ञातव्यं चेत् आङ्ग्लभाषां परित्यज्य कश्चित् शेक्स्पियर् साहित्यचिन्तनं करोति वा? इदानीं मूलभाषां परित्यज्य यस्यां भाषायां किञ्चित् लिखितम् अस्ति, ज्ञानं विज्ञानमस्ति, तां भाषां विहाय कुत्रचित् अपि मराठी भवतु, देशीयप्रान्तीय अस्माकं दैशिकभाषाः भवन्तु, तासां भाषाणां यः प्रयोगः अस्ति भाषां विहाय तत् प्रसरति वा? अतः भाषा अभ्यस्ता भवति चेत् श्रुत्वा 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 अभ्यस्ता भवति चेत् आत्मीया भवति। इदानीम् आत्मीयता कथं नष्टा जाता? संस्कृतकारणेन कठिनम् इति श्रुत्वा श्रुत्वा इति आत्मीयता नाशिता तैः। इदानीं संस्कृतं दूरे अस्ति, दूरतः प्रणमामः, केवलं सिंहासने उपवेशयामः। संस्कृतभाषा दैवीवाक् अस्ति, देवभाषा अस्ति, देवानां भाषा अस्ति, मनुष्याणाम्। एतत् सत्यं वा? देवभाषा नाम एतस्य उच्चारणेन मनसि, आत्मनि, हृदये एकः दैवभावः, दैवी सम्पत् वर्धते। अतः एषा देवभाषा। इदानीं तस्मिन् विषये अपि शोधकार्यं प्रचलति।
शोधकार्येण एतादृशः परिणामः आगच्छति। संस्कृतभाषा उच्चारणेन संस्कृतशब्दानां, संस्कृतवाक्यानां, संस्कृतसुभाषितानां मन्त्राणाम् उच्चारणेनापि अन्तःकरणे बहु परिष्कारः, संशोधनं, प्रदूषणराहित्यम् उत्पद्यते इति एतादृशी धारणा अस्ति। अतः देवभाषा नाम देवानाम्, इन्द्रादिदेवानां भाषा इति न, अपि तु देवतुल्यवृत्ति आनयनार्थम् अपि एषा भाषा प्रयुज्यमाना भवति चेत् स्वतः एव अन्तःकरणं शुद्धं भवति। अतः देवभाषा इयं कथयितुं शक्यते। अतः तस्याः व्यवहारः भवति। व्यवहारः द्विविधः, श्रवणव्यवहारः, प्रयोगव्यवहारः। वाग्रूपा वाणीतः व्यवहारः, किञ्च श्रवणमपि। श्रवणं तु स्वयमेव श्रवणं कर्तुं न शक्यते, कश्चित् अपरः वदति, वयं शृणुमः। तर्हि वक्ता च श्रोता च, कदाचित् अहं वक्ता भवामि, कदाचित् श्रोता भवामि। यथा कश्चित् बालः गृहे मातुः पक्षतः, गृहजनानां पक्षतः श्रुत्वा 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 एव तां भाषां जानाति, व्याकरणं विना, अनुवादं विना सः आदौ तां भाषां जानाति, व्यवहरति, अनन्तरं व्याकरणज्ञानं भवति। तद्वत् भाषायाः अभ्यासविषये, भाषायाः ज्ञानविषये, प्रयोगविषये एषः एव तर्कः सर्वासां भाषाणाम् अस्ति। संस्कृतभाषा काचित् भिन्ना भाषा एतस्यां दृष्ट्यां नास्ति। एषा भाषा तेन रूपेण एव बद्धपरिकरा व्यवहारमुखा भवितुम् अर्हति। श्रुत्वा श्रुत्वा श्रवणसंस्कारः आयाति। बारम्बारं शृणुमः चेत् शब्दाः अपि दृढा भवन्ति, शब्दज्ञानं वर्धते, वाक्यज्ञानं निष्पद्यते, कुत्रचित् अशुद्धिः शुद्धिः तयोः भेदः ज्ञायते। अतः तादृश संस्कारः भवति श्रवणसंस्कारः। श्रवणसंस्कारेण श्रुत्वा श्रुत्वा कश्चित् बालः यथा एकां भाषां, आङ्ग्लभाषा इव वैदेशिकीं भाषामपि सरलतया वक्तुं शक्नोति, तद्वत् एतस्याः भाषायाः श्रवणद्वारा संस्कारः उत्पद्यते चेत् तां भाषां सः कोऽपि वक्तुं पारयिष्यति, तत्र सन्देहः नास्ति। तृतीयं, प्रथमं तु किं करणीयं, किमर्थं नाम किमर्थं संस्कृतसम्भाषणं किमर्थम् एतस्य प्रश्नस्य उत्तरविषये प्रथमः विषयः संस्कृतं सर्वेषाम् अस्ति इति, भाषा अस्ति इति तादृशबोधसम्पादनं। तदर्थं संस्कृतभाषासम्भाषणं करणीयं, सर्वैः करणीयं, सर्वैः, जाति धर्म वर्ण इत्यादि भेदं विना सर्वैः क्रियते चेत् संस्कृतं सर्वेषाम् अस्ति। इदानीं वैदेशिकाः भवन्ति, कियत् सुन्दरम् उच्चारणं कुर्वन्ति। उच्चारणविधिः संस्कृते यादृशः विधिः कथितः अस्ति। एकैकस्य वर्णस्य, एकैकमपि वर्णस्य उच्चारणस्थानं, आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः, एतादृशविवक्षा, एतादृशस्पष्टता कुत्रापि नास्ति। सर्वविध उच्चारणस्य प्रसङ्गः। अतः सर्वे उच्चारयन्ति चेत्, सर्वे वदन्ति चेत् एषा सर्वेषां भाषा इति बोधः भवति। प्रथमः विषयः, प्रथमा उपलब्धिः। द्वितीया, एषा भाषा श्रुत्वा श्रवणमुखेन किञ्च भाषणमुखेन अभ्यस्ता भवितुम् अर्हति इति एतादृशः बोधः जागर्ति। यावत्कालं वयं केवलं सैद्धान्तिकं वदामः, संस्कृतभाषा भाषा अस्ति, अतः तस्याः व्यवहारेण सर्वं किमपि सम्पादयितुं शक्यते, किन्तु स्वयं न व्यवहरामः चेत् एतत् कथनं व्यर्थमेव भवति। अतः श्रवणसंस्कारः, भाषणसंस्कारः इति आनयनं चेत् एकः वर्गः मित्राणाम् अन्वयः भवतु। इदानीं सहस्रशः जनाः परस्परं सर्वं किमपि सम्पर्कं साधयन्ति संस्कृतेन इति महतः आनन्दस्य एषः विषयः। द्वितीयं। तृतीयं, भाषा आहरणं नैसर्गिकी क्षमता भवति। सर्वेषामपि क्षमता अस्ति, बालानाम् अस्ति तु अधिकं। बाल्यावस्थायाम् अस्माकमपि भाषा आहरणक्षमता अधिकं भवति। एकः बालः बहु न्यूनेन कालेन भाषाद्वयं, भाषात्रयं वक्तुम् अभ्यसितुं शक्तः भवति। उत्तरकाले तत्र काठिन्यम् आपतति। अतः भाषा आहरणम् एका नैसर्गिकी क्षमता मनुष्याणाम् अस्ति एव। तादृशक्षमता विकसनेन इदानीं वयं द्रष्टुं शक्नुमः, अनेकानि गृहाणि सन्ति, संस्कृतगृहाणि, तत्र सर्वे जनाः, बालाश्च संस्कृतेन न केवलं संस्कृतेन भाषन्ते, अपि तु संस्कृतेन विवादमपि कुर्वन्ति। मात्र अहं न करिष्यामि, अहं न गमिष्यामि, एवं न करोतु, एवं न भवतु इति
विवादमपि कुर्वन्ति, क्रीडन्ति, नृत्यन्ति, सर्वविधं सहजतया कुर्वन्ति इति किमर्थं, कथं कुर्वन्ति इति केन कारणेन, केन उपायेन? उपायेन नाम ग्रहणक्षमता तेषां सर्वथा उत्तमा भज्यते। मनुष्याणां पार्श्वे अस्ति, अधिकतया बालकानां कृते अस्ति। अतः तादृश भाषा आहरणं कठिनं नास्ति। भाषा प्रयोगः क्रियते चेत् स्वतः एव सा आत्मीया भवति। तृतीयः विषयः। चतुर्थमस्ति, यदि उदाहरणरूपेण केवलं वयं वदामः अस्माकं पार्श्वे चतुष्चक्रिका मम पार्श्वे अस्ति अथवा मम पार्श्वे वाहनम् अस्ति, कि वाहनमस्ति, कुत्र अस्ति? मम पोर्टिको मध्ये अस्ति वा शोरूम् मध्ये अस्ति। तेन वाहनेन किम् अस्ति? यदि तस्य मार्गे चालनं नास्ति, मार्गे चालनेन कदाचित् कापि बाधा अपि उत्पद्यते, किञ्चित् कुत्रापि कष्टम् अनुभूयते, सर्वं किमपि भवति, कष्टं वा सौकर्यं वा भवति, किन्तु तस्य तदेव सः एव उपयोगः मार्गे गमनं। चतुष्चक्रिका अस्ति चेत् चतुष्चक्रिकायाः, द्विचक्रिकायाः, कस्यापि यानस्य मार्गे गमनमेव उपयोगः। तद्वत् संस्कृतभाषायाः उपयोगः संस्कृतभाषणेन, भाषणं विना उपयोगः अस्ति संस्कृतम् अति उत्तमम् अस्ति, उत्तमतायाः किं प्रमाणं? सरलमस्ति तत् किं प्रमाणम्? एतदपि, एतस्य कृते अपि एषः प्रयोगः करणीयः। अर्थात् साक्षात् प्रयोगः क्रियते चेत् तस्य सम्यक् उपयोगः भवितुम् अर्हति। किञ्च अपरम् उदाहरणं, तरण अभ्यासः, सन्तरण अभ्यासः। कश्चित् सन्तरणविषये बहु किमपि पठितवान्, एवम् अस्ति, एवं करणीयम्, हस्तौ चालनीयौ, पादौ चालनीयौ, एवं करणीयं, किन्तु जलं न पश्यति, जले न अवतरति। एकस्मिन् दिवसे सर्वं पठित्वा MA करेस्पाण्डेन्स् कोर्स् द्वारा तरणविषये MA उपाधिं प्राप्तवान्, किन्तु एकवारमपि जले न अवतीर्णः। सम्यक् MA उपाधिम् आदाय एकस्मिन् दिवसे एव साक्षात् जलह्रदे प्रविशति चेत् किं भवति? पुनः उपरि न आगच्छति, सम्यक् तत्रैव अधः एव भवति, उपरि आगन्तुं सामर्थ्यं न भवति। अर्थात् शनैः जले प्रवेशः, जलस्य धर्मः, जलस्य स्थितिः, जलस्य तत्र गाम्भीर्यं, गभीरता, सर्वं किमपि विविच्य शनैः गम्यते चेत् समुद्रतरणमपि सन्तरणेन कर्तुं शक्नोति, कुर्वन्ति अपि बहवः जनाः कुर्वन्ति अपि। एकस्मिन् दिवसे न, समुद्रतरणाय, नदीतरणाय अपि ते शक्ताः भवन्ति, किन्तु एकस्मिन् दिवसे न। अभ्यासः तादृशः भवति चेत् तावत् कार्यं, दीर्घं महत्त्वपूर्णं कार्यं कर्तुमपि शक्यते। अतः पुनः शक्तिः कुत्र अस्ति? संस्कृतलिपयः सन्ति, अर्थात् अस्माकं पुरतः पुस्तकानि सन्ति, तत्र लिखितानि वाक्यानि सन्ति, श्लोकाः सन्ति, सुभाषितानि सन्ति, विविधानि वर्णनानि सन्ति, तत् पठामः, किन्तु तत्र वस्तुतः शक्तिः न भवति। शक्तिः भवति ध्वनौ, संस्कृत शब्दवर्ण उच्चारण ध्वनौ शक्तिः भवति। उच्चारणमुखेन सा शक्तिः वर्धते, सा शक्तिः तीव्रा भवति, तीक्ष्णा भवति, पुनः तत्र सामर्थ्यम् अधिकम् उत्पद्यते। अतः तद्विषये तदर्थमपि संस्कृतसम्भाषणं करणीयं। केवलं अतः स्तोत्रपाठकाले, काव्यपाठकाले पुरातनव्यवस्थायां पारायणम् आसीत्, काव्यपारायणं, पारायणं नाम वारं उच्चारणम् अभ्यासः, अभ्यासेन तत्र ध्वनिद्वारा शक्तिः वर्धते। तद्वत् वारं संस्कृत वाक्यानां प्रयोगं कुर्मः चेत् तेन ध्वनिना एषा अस्मदीया या शक्तिः विद्यमाना अस्ति अन्तःकरणे, सा शक्तिः वाग्रूपा एषा शक्तिः वर्धते, वाग् शक्तिः। अतः साक्षात् सरस्वत्याः वाग्देव्याः नाम वाक् अस्ति, वाक् सा एव सरस्वती। मुखं स्फुटं भवति, ध्वनिः आगच्छति चेत् शक्तिः अपि वर्धते, किञ्च आनन्दस्य अनुभवः भवति, आनन्दाय अपि एषः प्रयोगः कारणं भवति। अतः एतस्मिन् विषये संस्कृतसम्भाषणं किमर्थम्
इति प्रश्नः मनसि आयाति चेत् एते विषयाः एते लाभाः एतस्य सार्वजनिकता कथं प्रभाव आनयितुं शक्यते या स्थितिः आसीत् पुराकाले संस्कृतेन संस्कृतविषये यद् गौरवम् अस्माकं देशे आसीत् इदानीमपि अस्माकं द्वारा तदेव गौरवं पुनः स्थापितं स्यात् एतदर्थम् अस्माभिः यत्नः करणीयः। एतेन पुनः किं भवति अपरे अपि लाभाः भवन्ति इति द्रष्टुं शक्यते। इदानीं अपरः लाभः प्रथमः द्रष्टुं शक्यते भाषाभ्यासः भाषा अभ्यासस्य विषयः। भाषा कापि भाषा भवतु नाम अभ्यासं विना दूरं गच्छति। जन्म लभते कश्चित् बालकः मराठी अथवा गुजराती बालकः यदि जन्म लभते आङ्ग्लदेशे वा फ्रान्स् देशे वा कुत्रचित् अन्यत्र जन्म लभते तत्र सर्वत्र सर्वविध अभ्यासः इतरभाषया क्रियते चेत् तत्र स्थित्वा सः स्वस्य भाषां गुजरातीं वा मराठीं वा तेलुगुं वा कामपि भाषां न जानाति। व्यवहारपथतः दूरं भवति। अतः सः एकवारं यदि कश्चित् पृच्छति भवान् तु गुजराततः आगतवान् अस्ति, भवान् किमर्थं न वदति? ओहो अहं तु न जानामि नाम जानाति सर्वं ज्ञातुं शक्नोति। पुस्तकानि सन्ति, भाषा व्याकरणस्य ग्रन्थाः सन्ति, किन्तु अभ्यासः नास्ति, मुखस्य अभ्यासः नास्ति। अतः एतत् कष्टं वा अज्ञातं वा भवति। अतः एषा भाषा अभ्यसिता भवति, अभ्यासपथम् आरोहति चेत् पुनः स्वतः एव एषा मूलमार्गम् अनुसरति, मूलमार्गे द्रष्टुं शक्यते। एषः एकः लाभः। भाषा अभ्यसिता भूत्वा मूलपथे दृश्यमाना अग्रेसरा भवति। एषः लाभः एकः। द्वितीयः, भाषाविषये जनमानसे यत् अस्ति, यत् पूर्वमेव कथितं, जनमानसे एतादृशः बोधः अस्ति यत् एतत् कठिनं तादृशमानसपरिवर्तनं कथनेन न, कठिनं नास्ति भो इति कथनेन न, करणेन। वयं वदामः इदानीं सौभाग्यवशतः अस्मिन् देशे लक्षशः जनाः संस्कृतं वक्तुं शुद्धं वा अशुद्धं वा वक्तुं यतमानाः सन्ति। वदन्ति इति साक्षात् सहस्रशः जनाः सन्ति, वदन्ति। अनेक शतशः गृहाणि सन्ति, वदन्ति। तान् दृष्ट्वा वयं ज्ञातुं शक्नुमः जनमानसपरिवर्तनं तेन कारणेन कथं भवति। एकोऽपि दूरे भवति, कर्णाटके भवति वा, मध्यप्रदेशे भवति वा, देहल्यां वा, कुत्र असम प्रान्ते भवति वा चेदपि तद्दृष्ट्वा इदानीं सर्वविधसमाचारः सर्वैः ज्ञायते। तस्मिन् गृहे सम्पूर्णं गृहं संस्कृतम् अस्ति चेत् तद् विज्ञाय अस्माकं मनसि अपि उत्तमः प्रभावः आगच्छति। ओहो कियत् सुन्दरं सर्वविधव्यवहारः संस्कृतेन भवति। अतः संस्कृतं सरलं व्यवहारयोग्यम् अस्ति इति धारणा अपि आगन्तुं मनसि आयाति। अतः जनमानसपरिवर्तनाय एष भाषाविषये अस्माभिः यत्नः करणीयः, केवल कथनेन न। किञ्च स्वाभिमाननिर्माणं, तृतीयः पक्षः स्वाभिमाननिर्माणं। यथा फ्रांस देशे फ्रेंच भाषा, जर्मन देशे जर्मन भाषा, एवं तत्तद्देशेषु तत्तद्देशीय भाषा। भारतदेशस्य का भाषा, भारतीय भाषा का इति प्रश्नः आयाति चेत् का भाषा सम्पूर्ण भारतस्य भाषा भवितुम् अर्हति इति एतादृश स्वाभिमानप्रसङ्गः यदा आयाति तदा केवलं पुरतः संस्कृतभाषा एव दृश्यते। मान्याः संविधानसभायां डॉक्टर अम्बेडकर महोदयेन प्रस्तावः दत्तः आसीत् आदौ संस्कृतमेव सम्पर्कभाषा राजभाषा भवतु। कारणं संस्कृतस्य विषये कुत्रापि विरोधः नास्ति, सर्वेषु प्रान्तेषु अपि स्वीकार्यता अस्ति। कारणम् इदानीमपि राम, यथा उदाहरणं राम नाम दक्षिणभारते अपि अस्ति। श्रीरामस्वामी वेङ्कटरमण अस्माकं पूर्वतन राष्ट्रपतिः रामस्वामी, रामेश्वरम् उदाहरणं वदामि। उदाहरणं
भारतवर्षस्य सर्वं रामायणं रामस्य चरित्रं रामस्य वैशिष्ट्यम् उदात्तता इति सर्वं सर्वत्र अस्ति, सर्वस्वीकार्यमस्ति। रामायणस्य तादृशः प्रभावः। एकम् उदाहरणं, गीता सर्वत्र पठ्यते, सर्वत्र आद्रियते, सर्वत्र विचार्यते, विमृश्यते, तादृशव्यवहारः भवति, चर्चा भवति। अर्थात् एतेषां ग्रन्थानां या भाषा सा स्वतः एव अर्थात् भारतवर्षस्य आत्मनि विद्यमाना अस्ति। अतः तद्विषये जनानां स्वाभिमानः अस्ति। अहं भारतीयः अस्ति चेत् मम भाषा संस्कृतम् इति ते वदन्तु उत न वदन्तु, किन्तु मनसि भावः भवति वेदानां भाषा उपनिषदाम् अस्ति, अस्माकं सर्वेषामपि दर्शनानां शास्त्राणां ज्ञानवैभवानां सर्वेषामपि भाषा संस्कृतभाषा अस्ति। अतः अहं संस्कृतस्य विषये गौरवम् आवहामि। अहं भारतीयः अस्मि, भारतदेशे मम जन्म नाम, एतस्मिन् देशे संस्कृतम् अस्ति, अतः एतस्य देशस्य गौरवकारणेन ममापि गौरवं वर्धते इति तादृशस्वाभिमानः सर्वेषां भारतीयानां मनसि हृदि अस्ति। वयं वारं संस्कृतप्रयोगं कुर्मः, संस्कृतसम्भाषणं कुर्मः, संस्कृतसम्भाषणेन सर्वैः सह सम्पर्कं कुर्मः चेत् तादृशस्वाभिमानस्य संवर्धनं भवति। भारतीयता स्वाभिमानः, भारतीयसंस्कृतिविषये गौरवबोधः अपि वर्धते। तादृशगौरवबोधः देशस्य उन्नतये समृद्धये अतीव अपेक्षितः भवति इति सर्वे जानन्ति। अपराणि साधनानि स्युः नाम भाषाविषये संस्कृतभाषाकारणेन यादृशः गौरवबोधः अस्ति, तादृशगौरवबोधः इतरैः विषयैः नास्ति। इदानीं संस्कृतं चिन्तयतु नास्ति, संस्कृतं विना भारतस्य दृश्यं कीदृशं भवेत्, भारतं कः पृच्छेत्, कीदृशं वैशिष्ट्यं भवेत् इति कल्पयितुमपि न शक्यते। कल्पनायामेव भीतिः भवति। संस्कृतं विना भारतस्य कोऽपि परिचयः न भवति। सर्वेपि वेदाः उपनिषत् सर्वेपि सर्वमपि ज्ञानवैभवम् एतस्मिन् एव अस्ति। अतः स्वाभिमाननिर्माणम् एतेन भवति। तृतीयं, चतुर्थम् आकर्षणमपि भवति। आकर्षणं भवति। इदानीं विविधाः भाषाः भवन्ति, विविधाः भाषाः, अनेकाः भाषाः, अनेकानि साहित्यानि, अनेकाः विषयाः, किन्तु तस्मिन् प्रसङ्गे कश्चित् संस्कृतेन संस्कृतम् आश्रित्य, संस्कृतसुभाषितानि आश्रित्य, संस्कृतविमर्श, इदानीम् अस्माकं माननीयः प्रधानमन्त्री महोदयः सद्यः एव तर्हि सङ्घे शक्तिः खलु, विविधं कथम् उत्साहस्य महत्त्वं, कथम् आत्मनिर्भरतायाः कृते किम् अस्ति इति प्रतिविषये प्रतिवारं सः सुभाषितं वदति। तन्नाम वदति नाम केवलं प्रशंसाद्वारा न, कारणं प्रशंसां विधातुं न, अपि तु एतस्य उपयोगः यद्यत् कथितमस्ति उदारचरितानां तु वसुधैव कुटुम्बकम् इति तादृशबोधः मनसि एकं वचसि एकं कर्मणि एकं महात्मनां वचसि अन्यत् मनसि अन्यत् वचसि अन्यत् कर्मणि अन्यत् दुरात्मनाम् इति महात्म दुरात्मनोः भेदः एकेनैव सुभाषितेन ज्ञातुं शक्यते। एकेनैव सुभाषितेन आत्मनः स्थितिम् अहं कुत्र अस्मि इति तत् परीक्षितुं शक्यते। तत्तत् सुभाषितद्वारा इदानीम् आकर्षणं भवति जनानां। अहो, तथा प्रातःकाले जागरणकाले एव कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले तु गोविन्दः, प्रभाते करदर्शनं। किञ्च इदानीं यथा पृथिवीविषये, पृथिव्याः संरक्षणविषये, पल्यूषन् विषये, प्रदूषणस्य प्रदूषणनियन्त्रणविषये इदानीं बहु किमपि चिन्त्यमानमस्ति। अस्माकं जीवनं तु प्रारभते समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। अस्माकं संस्कृतिः एषः एतत् अङ्गीभूतमस्ति। भूमेः पार्श्वे गत्वा वयम् अस्माभिः क्षमा प्रार्थ्यते। हे मातृरूपा एषा भूमिः, एषा एव पोषयति इति मातृबोधः, मातृत्वबोधः तत्र तत्र प्रसारितः अस्ति इति तादृश आत्मनः बोधार्थमपि एषा भाषा प्रवर्तयति इति एतस्य वैशिष्ट्यं। किञ्च आत्मविश्वासनिर्माणाय, आत्मविश्वासः, इदानीम् आत्मनिर्भरविषये इदानीं प्रसङ्गः प्रसरति। आत्मनिर्भरता कथं भवेत्? आत्मनिर्भरता नाम संस्कृतद्वारा, संस्कृतदर्शनग्रन्थानां द्वारा
आत्मविषयकं चिन्तनं प्रसृतं यत्पिण्डे तद्ब्रह्माण्डे यत्पिण्डे तद्ब्रह्माण्डे एतादृशं चिन्तनं भारतीयं चिन्तनम् एव अन्यत्र कुत्रापि नासीत्। इदानीं सर्वे चिन्तयन्ति। इदानीं कोरोना कारणेन कोरोना प्रभाव कारणेन इदानीं सर्वे चिन्तयन्ति न्यूनाधिक्यं चिन्तयन्ति, किन्तु कोरोना कारणेन वैपरीत्य द्वारा चिन्तयन्ति यत् कुत्रापि किमपि भवति चेत् ब्रह्माण्डे पिण्डं तेन प्रभावितं भवति। पिण्डं व्यष्टिगतं यत् अस्ति समष्टिगत स्थितिद्वारा सुतरां प्रभावितं भवति। अन्यस्मिन् स्थाने भवतु नाम चैना देशे अथवा कनाडा देशे किञ्चित् भवति चेत् वयं निरपेक्षाः भूत्वा स्थातुं न शक्नुमः। एतत् सहजं स्वाभाविकं नास्ति एव। एतादृशः बोधः इदानीं जनानां कोरोना कारणेन इदानीं बोधः आयाति। इदानीं सर्वत्र समाना स्थितिः। कोऽपि तदर्थं स्वातन्त्र्यं नार्हति। स्वातन्त्र्यं कस्यापि पार्श्वे नास्ति। सर्वे प्रभाविताः भवन्ति। कारणं एकमेव ब्रह्माण्डम्, एकः एव धर्मः, एकः एव नियमः। तेन नियमेन सर्वेपि प्रतिबद्धाः। एतादृशी धारणा, एतादृशी भावना, एतादृशः बोधः संस्कृत आचार्यैः विद्वद्भिः महर्षिभिः ऋषिभिः पूर्वमेव कथितमस्ति। यत्पिण्डे तद्ब्रह्माण्डे देही बोधः आत्मा अत्रैव अस्ति। एतत् मिश्रितमस्ति। आत्मा देही देह इति उभयोः मेलनम् अस्ति अस्मिन् देहे, न केवलं देहः। इदानीं केवलं देहविषये चिन्तयन्तः सन्ति वैज्ञानिकाः। तत्तद्विषये इदानीं देहिनः कारणेन, देहिनः स्वभावकारणेन, आत्मनः स्वभावकारणेन, मनसः वृत्तिकारणेन, बुद्धेः प्रयोगकारणेन किं कः विनाशः भवति संसारे, विनाशः जायमानः अस्ति। सर्वविधचिन्तनम् इदानीं प्रवर्तते। एतादृशं चिन्तनं तु संस्कृतशास्त्रेषु पूर्वमेव अस्ति। अतः संपूर्ण वसुधायाः विषये सामग्रिकता दृष्ट्या सर्वमपि आदाय विविच्य चिन्तनं प्रवर्तितम् अस्ति संस्कृतग्रन्थेषु। अतः एतेन आत्मविश्वासः भवति। अहम् अस्मि, तत्त्वमसि, अहं ब्रह्मास्मि। अर्थात् सम्पूर्ण ब्रह्माण्डस्य यत् तत्त्वं तदेव तत्त्वं मयि निहितमस्ति। तस्य एकः अंशः अहम् अस्मि। तादृशबोधः आयाति चेत् कोऽपि अनाचारं दुराचारं कर्तुं न प्रभविष्यति। इदानीम् आत्मवत् सर्वभूतेषु इति वदामः। आत्मवत् सर्वभूतेषु तादृशबोधः कुत्र अस्ति? अस्माकम् अत्र अस्ति। आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः। आत्मवत् सर्वभूतेषु यथा मम प्रातुकुल्यं, यथा मम कृते कश्चित् मम शरीरे व्रणः भवति चेत् यावत् कष्टं भवति, अपरस्यापि तदेव तेन एव कारणेन व्रणकारणेन कष्टं भवितुमर्हति इति सहानुभूतिः, समबोधः, सहृदयताबोधः, सौमनस्यं, सौहार्द्यं, सद्भावः इति सर्वविधतत्त्वमत्र निहितमस्ति। किन्तु प्रयोगं विना, संस्कृतप्रयोगं विहाय केवलं चिन्तनं प्रवर्तते चेत् आंशिकं 50%, अर्धं तु नष्टम्, अर्धं तु गतम्, अर्धम् असुरक्षितं जातम्। अतः पूर्णसुरक्षायाः कृते, पूर्ण उपलब्धे कृते पूर्णरूपेण भाषापि तद्गत ज्ञानमपि उभयोः संरक्षणं भवेत्। न केवलं ज्ञानम् अस्ति इति तेन कारणेन, एतावत् पर्यन्तं केवलं ज्ञानम् अस्ति, विमर्शः अस्ति, तत् उपलभ्यते इति तेन सन्तुष्टिः। इदानीम् उपाधिं लब्ध्वा अपि संस्कृतकारणेन, संस्कृतं केवलं जीविकार्थं, संस्कृतं केवलं कथमपि चालनार्थं जीवने एतादृशबोधः आयाति स्म। किन्तु संस्कृतं जीवनस्य मूलं। संस्कृतं भारतीयसंस्कृतेः मूलं। यथा संस्कृतिः वृक्षवत् भवति, मूले भवति संस्कृतं। भारतीयसंस्कृतिः वृक्षवत्। तर्हि वृक्षः तु दृश्यते, शाखा दृश्यन्ते, प्रशाखा दृश्यन्ते, फलानि पुष्पाणि पर्णानि दृश्यन्ते, किन्तु मूलं न दृश्यते चेदपि मूलम् अस्ति, मूलं सुरक्षितम् अस्ति। अतः एषः वृक्षः, महान् वृक्षः सुरक्षितः अस्ति। मूलं नश्यति चेत् तदपि स्वतः एव मूले नष्टे का कथा शाखायाः प्रशाखायाः पर्णानां पुष्पाणां वा फलानां वा।
अतः मूलं संरक्षणीयं चेत् संस्कृतेन व्यवहारः, संस्कृतप्रयोगः, संस्कृतसम्भाषणं करणीयम्। इदानीं कश्चित् एतत् भवति दूरम् आगच्छामः चेत् अस्माकम् अन्वयः अस्माकं देशस्य संस्कृतिः अन्वयसंस्कृतिः सः अन्वयः एतस्यां भाषायां साक्षात् द्रष्टुं शक्यते। प्रकृतिप्रत्ययोः अन्वयः सम्बन्धः नितरां सुदृढः समवायसम्बन्धः नित्यसम्बन्धः भवति। यथा वयं कुत्र भवामः संसारे कुत्र भवामः स्वस्य मातुः पुत्रः भूत्वा भवामः। पुत्रः इति पितुः पुत्रः, भ्रातुः भ्राता, सहोदरस्य सहोदरः, सहोदर्याः सहोदरः, सहोदरस्य सहोदरी इति कुत्र भवामः चेत् तादृशं चिन्तनं, तादृशम् अन्वयं, सम्पर्कं, सम्बन्धम् आदाय चलामः। श्लोकेषु अपि तादृशः अन्वयः भवति। अन्वयः कर्ता क्रिया इति अन्वयः, क्रिया कर्म इति अन्वयः। अन्वयमुखी यथा अस्माकं संस्कृतिः व्यष्टि संस्कृतिः न, समष्टि संस्कृतिः। सर्वान् आदाय चलामः, सर्वे अस्माकं पार्श्वे, सर्वे आत्मीयाः सन्ति, आत्मीयभावम् आदाय चलामः। संस्कृतभाषा स्वस्वभावकारणेनापि तदपि दर्शयति। संस्कृतभाषायां सर्वेपि एकमेव आकाङ्क्षा, योग्यता, सन्निधिः इति त्रिभिः गुणैः युक्तानां पदानां समूहः एव वाक्यं भवति, न केवलं पदानां समूहः। अतः अर्थात् अन्वितानां पदानां समूहः यथा संस्कृतभाषायामस्ति, सा द्योतयति एषा भाषा यत् संस्कृत अस्माकं जीवनमपि, भारतीयं जीवनम् अन्वयमुखी अस्ति, सम्बन्ध आधारितम् अस्ति, विच्छेद आधारितं नास्ति, व्यष्टि आधारितं नास्ति, व्यक्ति आधारितं नास्ति। सर्वः कोऽपि व्यक्तितः व्यक्तिशः जीवति, प्राणान् स्वप्राणैः जीवति, किन्तु सम्पूर्णं परिवारं, समाजं, राष्ट्रम् आदाय एव सः चलति, विकसितः भवति इति एतादृशी या धारणा, सा धारणा अपि संस्कृतभाषाद्वारा प्रतिफलिता भवति। महोदयाः, महान् समयः मया स्वीकृतः। संस्कृतसम्भाषणं किमर्थम् इति, संस्कृतसम्भाषणस्य किं महत्त्वम् इति तथा मति तस्य जनस्य बोधः स्फुरितः। तेन रूपेण मया कश्चित् विषयः उपस्थापितः। यत् किमपि अस्ति अस्मिन् विषये सर्वं गुरूणाम्, आचार्याणां, ऋषीणां, महर्षीणाम्, अस्माकं पूर्वजानां ये सम्पूर्णं जीवनं, तेषां जीवनं त्यागमयं जीवनं, तपोमयं जीवनं, सत्यमयं जीवनं, अहिंसा, अस्तेय, अपरिग्रहादि विशिष्टगुणमयं जीवनं जीवितवन्तः ये, तेषामेव एतत् सर्वं तत्त्वं, ज्ञानवैभवं, तेषां कारणेन अस्माकं पार्श्वे विशालः ज्ञानभण्डारः अस्ति, ज्ञानरत्नभण्डारः अस्ति। ते तत्सर्वं किमपि अस्माकं पार्श्वे बहु रत्नानि सन्ति, तानि एव रत्नानि सन्ति। किञ्च या कापि त्रुटिः सा मम एव वैयक्तिक कारणेन। अतः सर्वान् तान् पूर्वजान्, ऋषीन्, आचार्यान्, चिन्तकान्, दार्शनिकान्, तत्त्वविदः भूयः प्रणम्य सर्वेषां भवतां कृते महता धैर्येण भवन्तः श्रुतवन्तः, तदर्थमपि कृतज्ञतां विज्ञाप्य विरमति अयं जनः। मम त्रुटिविषये क्षन्तव्यः। यदि कश्चित् विषयः सः आचार्येभ्यः भूयः पुनः समर्प्य सर्वेषां कृते पुनः कृतज्ञतां विज्ञाप्य विरमति अयं जनः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।